श्रीमद् वाल्मीकि रामायणं किष्किंदा कांडं सप्तषष्टितमः सर्गः। जलधि मुल्लंघयितुं धृत ब्रह्मरूपो हनुमान् कपिभ्योत्सारणाय निजप्रभावं अनुवर्णयन् महेन्द्राचल मारुह्य सागरमुत्तरितुं व्यवस्यति। तं दृष्ट्वा जृम्बमानं ते क्रमितुं शतयोजनं वेगेन पूर्यमानं च सहसा वानरोत्तमं सहसा शोकमुत्सृज्य प्रहर्षेण समन्विताः विनेदुस्तुष्टुवुश्चापि हनुमन्तं महाबलं प्रहृष्टा विस्मिताश्चापि ते वीक्षन्ते समन्ततः त्रिविक्रमं कृतोत्साहं नारायणमिव प्रजाः। संस्तूयमानो हनुमान् व्यवर्धत महाबलः समाविद्य चलाङ्गूलं हर्षोद्बलमुपेयिवान्। तस्य संस्तूयमानस्य वृद्धैर्वानरपुङ्गवैः तेजसा पूर्यमानस्य रूपमासीदनुत्तमं यथा विजृम्भते सिंहो विवृते गिरिगह्वरे। मारुतस्यौरसः पुत्रस्तथा सम्प्रति जृम्भते अशोभतमुखं तस्य जृम्भमानस्य धीमतम् अम्बरीशोपमं दीप्तं विधूमैव पावकः। हरीणामुत्थितो मद्या सम्प्रहृष्टतनूरुहः अभिवाद्य हरीन् वृद्धान् हनुमानिदमब्रवीत्। आरुजन् पर्वताग्राणि हुताशनसखोनिलः बलवान् अप्रमेयश्च वायुराकाशगोचरः। तस्याहं शीघ्रवेगस्य शीघ्रगस्य महात्मनः मारुतस्यौरसः पुत्रः प्लवनेनास्मि तत्समः। उत्सहे यहि विस्तीर्ण मालिस्वन्तमिवाम्बरं मेरुं गिरिमसङ्गेन परिगन्तुं सहस्रशः। बाहुवेगप्रणुन्नेन साहरेणाहमुत्सहे समाप्लावयितुं लोकं सपर्वतनदीहृदम्। जुङ्गवा वेगेन भविष्यति समुत्थितः समुत्थित महाकाग्राहः समुद्रो वरुणालयः। पन्नगाशनमाकाशे पतन्तं पक्षिसेवितं वैनतेयमहं शक्तः परिगन्तुं सहस्रशः। उदयात् प्रस्थितं वापि ज्वलन्तं रश्मिमालिनम् अनस्तमितमादित्यम् अहं गन्तुं समुत्सहे। ततो भूमिमसंस्पृष्ट्वा पुनरागन्तुमुत्सहे प्रवेगेणैव महता भीमेन प्लवगर्षभाः। उत्सेहयमतिक्रान्तुं सर्वानाकाशगोचरान् सागरान् शोषयिष्यामि धारयिष्यामि मेदिनीं पर्वताश्चूर्णयिष्यामि प्लवमानः प्लवङ्गमः। हरिष्याभ्युयुर्वेगेन प्लवमानो महार्णवं लतानां विविधं पुष्पं पादपानां च सर्वशः। अनुयास्यति मामद्य प्लवमानं विहाय सा भविष्यति हि मे पन्ता स्वातेः पन्ता इवाम्बरे। चरन्तं घोरमाकाशम् उत्पतिष्यन्तमेव च। उवाच परिहं संहृष्टो जाम्बवान् प्लवगेश्वरः वीरवेकेसरिनः पुत्र वेगवन् मारुतात्मज।
ज्ञातीनां विपुलशोकस्त्वया दात प्रणाशितः तव कल्याणरुचयः कपिमुख्याः समागताः मङ्गलान्यर्थसिद्ध्यर्थं करिष्यन्ति समाहिताः ऋषीणां च प्रसादेन कपिवृद्धमतेन च गुरूणां च प्रसादेन सप्लवत्वं महानवं यथा श्यामश्चैकपादेन यावदागमनं तव त्वद्गतानि च सर्वेषां जीवनानि वनौकसां ततश्च हरिशार्दूलस्तानुवाच वनौकसः कोऽपि लोकेन मे वेगं प्लवने धारयिष्यति एतानीह नगस्यास्य शिलासङ्कटशालिनः शिखराणि महेन्द्रस्य स्थिराणि च महान्ति च येषु वेगं गमिष्यामि महेन्द्रशिखरेष्वहं नानाद्रुमविकीर्णेषु धातुनिष्पन्दशोभिषु एतानि मम वेगं हि शिखराणि महान्ति च प्लवतो धारयिष्यन्ति योजनानामितशतं ततस्तु मारुतप्रज्ञः सहरिर्मारुतात्मजः आरुरोहनगश्रेष्ठं महेन्द्रमरिमर्दनः वृतं नानाविधैः पुष्पैः मृगसेवितशाद्वलं लताकुसुमसम्भातं नित्यपुष्पफलद्रुमं सिंहशार्दूलसहितं मत्तमादङ्गसेवितं मत्तद्विजगणो दृष्टं सलिलोत्पीडसङ्कुलम् महद्भिरुच्छ्रित श्रृङ्गै महेन्द्रस्य महाबलः विचचार हरिश्रेष्ठो महेन्द्रसमविक्रमः बाहुभ्यां पीठितस्तेन महाशैलो महात्मना ररासि सिंहबिहदो महान् मत्त इव द्विपः मुमोच सलिलोत्पीडान् विप्रकीर्णशिलोच्छयः वित्रस्त मृगमातङ्गः एकम्पित प्रकम्पित महाद्रुमः नानागन्धर्वमुदिनैः पानसंसर्गकर्कषैः उत्पतद्भिर्विहङ्गैश्च विधरणगणैरपि त्यज्यमानमहासानुः सन्निलीनमहोरगः शैलशृङ्गशिलोत्पातस्तदा भूत्य महागिरिः निःश्वसद्भिस्तदा तैस्तु भुजगै गैरधनिसृतैः सपताक इवा भाति स तदा धरणीधरः ऋषिभिस्त्रासं त्राससम्भ्रान्तैः त्यज्यमानशिलोचयः सीदन् महति कान्तारे सार्थहीन इवाद्वगः स वेगवान् वेगसमाहितात्मा हरिप्रवीत परवीरहन्ता मनःसमादाय महानुभावो जगामलङ्का मनसा मनस्वी इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे सप्तषष्टितमः सर्गः।